नमस्कारः, स्वागतम्। भवन्तः रेडियो उडान् द्वारा अस्मान् शृण्वन्ति। अहं पद्मा अस्मि। अहं कथा कथयित्री, नाटक अभिनेत्री च। अद्य स्पेक्ट्रम् दि अवेर्नेस् प्रोजेक्ट् इति संस्था रेडियो उडान् इति आकाशवाणी सहभागिन्या सह मल्टीलिङ्ग्वल् भारत् 4.0 सहयोगेन सकारात्मक समाजस्य निर्माणम् इति उपक्रमस्य अंशतः एतां वार्तां भवद्भ्यः प्रस्तौति। एषा संस्था ऑटिज्म स्पेक्ट्रम, न्यूरोडाइवर्स् तथा दिव्यांगव्यक्तीनां, बालकानां, युवानां, कुटुम्बानां च समर्थनार्थं समुदायानां भूमिकां विषये जागरूकतां निर्मातुं सततं कार्यं करोति। अस्मिन् वर्षे अस्माकं चर्चा विषयः अस्ति समाजे सर्वेषां कृते सुरक्षितस्थानानां निर्माणम्। वयं सर्वे जानीमः यत् समावेशनं केवलं मातापितॄणां वा चिकित्सकानां वा दायित्वं नास्ति खलु। समुदायाः अपि अत्यन्तं महत्त्वपूर्णां भूमिकां वहन्ति। यदा समाजे तादृशानि स्थानानि भवन्ति यत्र जनाः सुरक्षिताः अनुभवन्ति, सम्मानिताः, समर्थिताः, स्वीकृताः च भवन्ति, तदा एव समात्कारक समाजः निर्मीयते। रेडियो उडान् इति आकाशवाणी सहभागिन्या सह मल्टीलिङ्ग्वल् भारत् इति उपक्रमस्य चतुर्थं संस्करणम् आचरितुं वयं गर्वम् अनुभवामः। अन्तर्राष्ट्रीय मातृभाषा सप्ताहस्य अवसरे फेब्रुवरी मासे 14th to 21st वयं भारतीय प्रादेशिक भाषासु संवाद शृङ्खलाम् आयोजयामः। एते संवादाः विविधता, समता, समवेशनम्, आत्मभावम् इति मूल्येषु केन्द्रिताः सन्ति। भिन्न भिन्न भाषाभिः वयम् अधिकान् ज्ञानान् प्राप्नुमः। तथैव एतदपि दर्शयामः यत् अस्माकं चिन्तने, वृत्तौ, आचरणे च लघु परिवर्तनमपि समाजे महान् परिवर्तनम् आनयितुं शक्नोति। एतादृशात् परिवर्तनात् एकता वर्तते, समाजः अधिकं संस्कृतः भवति तथा सर्वेषां कृते सुरक्षितः समाजः निर्मीयते। अद्य विजया महोदया अस्माकं मध्ये उपविशति। स्वागतं महोदये। नमस्ते पद्मा भगिनी। विजया महोदया विशेष शिक्षिका अस्ति, विशेषतः पठन वैकल्यं दट् इस् लर्निंग डिसेबिलिटीस्, डिस्लेक्सिया इति क्षेत्रे। एकस्मिन्नेव क्षेत्रे छात्राणां कृते टेक्नोलॉजी इत्यस्य अत्यन्त नवीन उपयोगाय सा राष्ट्रीय पुरस्कारमपि प्राप्तवती अस्ति। तत्रैव सा संस्कृत प्रशिक्षिका अपि अस्ति। अद्य पर्यन्तं भारतदेशस्य भिन्न भिन्न प्रदेशेभ्यः तथा विदेशेभ्यः अपि 760 छात्राः 760 स्टूडेंट्स् संस्कृत अध्ययनार्थं तस्याः पाठ्यकेन्द्रे नामाङ्किताः सन्ति। एता पाठ्यकेन्द्रे सा 30 शिक्षकैः सह सञ्चालयति। एतत् सर्वं कार्यं स्वेच्छा निःशुल्कम् एव क्रियते। अद्य समाजे सर्वेषां कृते सुरक्षितस्थानानां निर्माणम् इति विषये स्वानुभवान्, स्वदृष्टिकोणान् च अस्माभिः सह विभाजयिष्यति विजया महोदया। महोदये, प्रथमं प्रश्नः अस्ति, न्यूरोडाइवर्स् बालकानां मातृपितॄणां वृत्तौः अवगमने च का परिवर्तनाः आवश्यकाः? नमस्ते पद्मा भगिनी, भवती सम्यक् रूपेण परिचयं कृतवती। इदानीं न्यूरोडैवर्सिटी नानाविधाः सन्ति। एक एव रूपेण सर्वेषां बालकानां समस्या न भवति। अनेकवारं प्रौढाः च मातापितरौ च ऑटिज्म स्पेक्ट्रम स्थितं बालकं सम्यक् अवगन्तुं न शक्नुवन्ति। अहम् एक अनुभवं वदामि, मम अनुभवम्। एकं बालकं स्मरामि। सः अल्प एकाग्रः आसीत्।
यानकालः अपि अत्यल्पः एव आसीत्। सः शान्तः, सङ्कोचशीलः च, आज्ञां पालयितुं न इच्छति एव दृश्यते स्म। अहं तं बालकं कथं परिवर्तितवती? अनेकानि कार्याणि न कृतवती, केवलं श्रवणं कृतवती। तथा अहं दृष्टवती, निरीक्षणम् अपि कृतवती। स बस्यानानां विषये अत्यन्तं रुचिं धारयति। विभिन्न बस् मातृकाः, यानमार्गाः, एञ्जिन् प्रकारकाः, आसन्नसङ्ख्याः च विषये बहु तात्पर्यमासन्। सः सर्वं जानाति स्म। तदा तस्मिन् समये गूगल् अपि अतीव प्रसिद्धं न आसीत्। तथापि सः पत्रिकाभ्यः अन्यस्रोतसः च एतत् सर्वं ज्ञातवान्। ततः बस्यानविषये तस्य तात्पर्यम् अहं कुटुम्बं प्रति उक्तवती। लघु बस् मातृकाचित्राणि, चलनचित्राणि, बस् यात्राः च लघुकार्याणि कृत्वा प्रोत्साहरूपेण उपयुक्ताः आसन्। फलं किं? सा 12 वर्षानन्तरं 12 कक्ष्यां उत्तीर्णं प्राप्तवान्। अनन्तरं सः ट्रावेल् टिकेटिङ्ग् लाजिस्टिक्स् इति क्षेत्रे प्रशिक्षणमपि स्वीकृतवान्। अद्य सः ट्रावेल् एजेन्सी मध्ये कार्यं करोति। बस् मार्गनियोजस्य विशेषज्ञः अस्ति। अहं तस्य विवाहे अपि आमन्त्रिता आसम्, अत्र गतवती। अतः मम अभिप्रायः, बालकस्य दुर्बलतां न पश्यामः, तस्य रुचि, तस्य सामर्थ्यम् एव पश्यामः चेत् समाजे परिवर्तनं भविष्यति। तदेव मातृपितृषु मनसि स्थापनीयम् इति मम मतः। धन्यवादः। सम्यक् सम्यक् महोदया, भवत्या अनुभवं बहु समीचीनमस्ति। अग्रिम प्रश्नं पृच्छामि। अद्य स्पर्धा अधिकम् अस्ति, अतः न्यूरो डैवर्स् तथा डिस्लेक्सिक् बालकः जीवने कथं सफलः भवितुं शक्नोति? अत्र अपि एकं कार्यमहं स्मरामि। एका बालिका, सा उच्च माध्यमिकविद्यालये अध्ययने आसीत्। भाषाविषये सा डिस्लेक्सिक् युक्ता आसीत्, पठनवैकल्यम् आसीत् भाषाविषये। किन्तु गणितं तथा विज्ञानम् अथवा पोधुविज्ञानं तस्याः प्रियविषयाः आसन्। सा आङ्ग्लेयभाषायाम् अपि कदाचित् वक्तुं, लिखितुं, पठितुं च शक्ता आसीत्। किन्तु अस्माकं भारते द्वितीयभाषा अस्ति वा, हिन्दी, तस्याः कृते अतीव कठिनविषयः अभवत्। तस्य कारणेन सा परीक्षा न उत्तीर्णा अभवत्। सर्वदा तस्याः शतमानं न्यूनमेव आसीत्। ततः तस्याः अध्ययने रुचिमपि गता। नूतनभाषा अध्ययन असमर्थतया सा बहुविध तत्रैव स्थगिता अभवत्। तदा एक मल्टी डिसिप्लिनरी टीम् सहायेन मनोवैज्ञानिक, सामाजिककार्यकर्ताः, विशेषशिक्षिकाः एवं बहुविध दलस्य सहयोगेन सा बालिका डिस्लेक्सिक् युक्ता इति प्रमाणपत्रं प्राप्तवती। अतः CBSE परीक्षायां तस्मात् एकस्मात् विषयान् सा मुक्तिम् अलभत। अनन्तरं उन्नतश्रेणी प्राप्तवती। इदानीं सा बालिका MBBS पूर्णं कृत्वा वैद्या अस्ति, चिकित्सालये सेवामपि करोति। विषयविज्ञानिकाः रूपेण मम मतः एतत् वयं बालकस्य दुर्बलतासु न तस्य समर्थेषु एव ध्यानं दद्मः, तदा एव बालकः अथवा बालिका जीवने उन्नतिं कर्तुं शक्नोति। अति उत्तमम्, अति उत्तमम्। महोदया, भवती मनोवैज्ञानिका अस्ति, संस्कृतशिक्षिका अपि। भवत्याः अनुभवे संस्कृतजपः, श्लोकश्रवणम् इत्यादि न्यूरोडैवर्स् बालकेषु किं प्रभावं करोति? मम अनुभवे संस्कृतं न्यूरोडैवर्स् व्यक्तिभ्यः अतीव उपकारं भवति। इयं भाषा सर्वासां भाषाणां जननी वा? संस्कृतश्लोकः पठनेन अथवा केवलं श्रवणेन अपि मस्तके परिवर्तनं भवति। ध्वनिः, तालः, एकाग्रता वर्धते, चिन्ता न्यूनता भवति, भावनानां सन्तुलनं च, मनसि शान्तिम् आनयति। कालक्रमेण आत्मविश्वासः वर्धते, आन्तरिकस्थैर्यं च लभ्यते।
अतः संस्कृत केवलं भाषा न, सुरक्षितं शान्तं पालनकारी च स्थानं भवति। सम्यक् उदाहरणं दत्तवती, धन्यवादः। विजया महोदये, भवत्याः अनुसारं समाजे सुरक्षितं स्थानं किं, तत् कथं निर्मीयते? एक उदाहरणमपि उक्त्वा अहं तद् वदामि। एक विशेषशिक्षिका मनोवैज्ञानिका च रूपेण मम विद्यालये बालकैः सह अनेकाः अनुभवाः सन्ति। अहम् एकं बालकम् इदानीमपि स्मरामि। स 7मी कक्षायाम् अध्ययने आसीत्। स सदा विचलिता भवति। स शिक्षकः मन्यते सा दुर्बलः छात्रा, तस्याः भविष्यं नास्ति इति। कदाचित् तान उक्तेषु समयेषु शिक्षिकाः बालकान् मन्दः, आलस्य, असफलता इति शब्दैः सम्बोधयति। ते एतेषां शब्दानां दीर्घकालीनप्रभावं न पश्यन्ति। यदा अहं तं बालकं द्रष्टुम् आमन्त्रिता, अहं तं तानवविहीनसमये दृष्टवती। क्रीडाङ्गणे मित्रैः सह, कलाकक्षायां च। तत्र अहम् एककार्यं निरीक्षणं कृतवती। सा सङ्गीते अतीव निपुणः अस्ति। सा सरलतया गीतानि श्वसनेन, इदानीं विसिलिङ्ग् स्वीकर्तुं शक्नोति स्म। ततः अहं शिक्षिकाम् उक्तवती, सा विद्यालयस्य प्रार्थनागीतं सम्यक् रूपेण सा स्वीकृतवान्। तस्य समये अहं सर्वा अध्यापिकाम् उक्तवती, एकवारं तस्य कृते एक अवसरं ददातु इति। सा असेम्ब्लि मध्ये सा एक प्रार्थनागीतं श्वसनेन गायितुम् अवसरं दत्तवन्तः। विसिलिङ्ग् कृत्वा श्वसनरूपेण तदेव विसिलिङ्ग् कृत्वा सित्कारेण गीतं गातुम् अवसरं दत्तवन्तः। सर्वे छात्राः वा अध्यापिका वा आनन्दिता अभवन्। बालकाः प्रशंसां करताडनं त अलभत। शिक्षिकाः अपि तस्य गुप्तज्ञानं द्रष्टुम् आश्चर्यम् अनुभूतवन्तः। एकक्षणमेव तस्याः जीवने परिवर्तनबिन्दुः अभवत्। मित्रेभ्यः प्रोत्साहनात्, विश्वासात् च एकाग्रता शनैः वर्धिता। अनन्तरं सा अध्ययने तथा सामाजिककौशलासु अपि उन्नतिं कृतवान्। अतः भवती एकप्रश्नं पृच्छवती, सुरक्षितस्थानम्। अतः सुरक्षितस्थानं तदेव अस्ति यत्र वातावरणं बालकस्य साहाय्यं करोति, यत्र बालकः सम्मानम् अथवा आत्मविश्वासम् अनुभवति, यत्र स निसङ्कोचम् आत्मविश्वासेन वक्तुं शक्नोति, नूतनकार्यं कर्तुं धैर्यं प्राप्नोति, तदेव सुरक्षितस्थानं समाजः निर्मीयते इति मम अभिप्रायः। सत्यं सत्यम्, अहं सहमता अस्मि। महोदया, एतान् सुन्दरान् अनुभवान् अस्माभिः दत्तवती, धन्यवादः। अस्माकम् एतां वार्तालापं समाप्यन्तः। वयं श्रोतॄन् आमन्त्रयामि, वयं सर्वे मिलित्वा अस्माकं दायित्वं चिन्तयामः। प्रत्येकः जनः भिन्नः अस्ति, एतत् वयं स्वीकरोमः। अस्माकं चिन्तने, वचने, कर्मणि च सम्मानं दर्शयामः। आगच्छन्तु, वयम् अस्माकं समुदायं सर्वेषां कृते सुरक्षितं, स्वागतशीलं च निर्मामः। अवसाने अद्य वयं भवद्भ्यः एकां सरलां प्रतिज्ञां स्वीकारयितुम् आमन्त्रयामः। अहं प्रतिज्ञां करोमि, अहं समावेशिका भविष्यामि, प्रत्येकस्य वैशिष्ट्यं स्वीकरिष्यामि इति। अन्ते अस्माकम् आदरणीय अतिथेः विजया महोदये हृदयात् धन्यवादः। तथा धन्यवादः पद्मा महोदये। इदानीम् अहमपि धन्यवादान् प्रकटितुम् इच्छामि। मम कृते एकम् अवसरं दत्तवती, तत्कृते अहम् इदानीं धन्यवादान् रेडियो उडान् प्रति अपि धन्यवादान् प्रकटितुम् इच्छामि। सर्वेषां कृते नमस्कारः। सम्यक्। रेडियो उडान् संस्थायाः संस्थापकाय श्री दनिश महाजन महोदयाय, तस्य दलाय च विशेषं धन्यवादः। श्रवणाय धन्यवादः। कृपया आगामि कार्यक्रमेषु अपि अस्माभिः सह संयुक्ता तिष्ठन्तु। थैंक यू।